ॐ गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूडव अध्यायं क्षेत्रक्षेत्रज्ञविभागयोगं पन्नवश्लोकम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा ఆధ్యాత్మ జ్ఞానము నిరంతరము కలిగి ఉండుట తత్వజ్ఞానము యొక్క గొప్ప ప్రయోజనము తెలుసుకొనుట జ్ఞానము అని వీటికి వ్యతిరేకమైనవి అజ్ఞానము అని తెలుపబడినది అధ్యాత్మ జ్ఞాన నిత్యత్వం అధ్యాత్మ జ్ఞాన నిత్యత్వం అధ్యాత్మ జ్ఞాన నిత్యత్వం అధ్యాత్మ జ్ఞాన నిత్యత్వం र्थदर्शनम् तत्त्वज्ञानार्थदर्शनम् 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 अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति एतज्ज्ञानमिति <वस्क्ष्था> प्रोक्तं प्रोक्तम् एतज्ज्ञानमिति प्रोक्तम् एतज्ज्ञानमिति <अग्णामे> प्रोक्तम् <वस्क्ष्था> एत अज्ञानम् <थी> <वस्क्षिय> अज्ञानं यदतोऽन्यथा यदतोऽन्यथा अज्ञानं यदतोऽन्यथा अज्ञानं यदतोऽन्यथा एतज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा एतज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वम् अध्यात्मज्ञानानित्यत्वम् अध्यात्मज्ञाननित्यत्वम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् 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 अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ञानमिति एतज्ञानमिति प्रोक्तम् प्रोक्तम् एतज्ञानमिति प्रोक्तम् एतज्ञानमिति प्रोक्तम् अज्ञानम् अज्ञानं यदतोऽन्यथा यदतोऽन्यथा अज्ञानं यदतोऽन्यथा अज्ञानं यदतोऽन्यथा एतज्ञानमिति प्रोक्तमज्ञानं यदतोन्यथा एतज्ञथा यदत अध्यात्मज्ञाननित्यत्वम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् तत्त्वज्ञानार्थदर्शनम् एतज्ञानमिति प्रोक्तम् एतद् प्रोक्तम् अज्ञानं यदतोऽन्यथा अज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वम् अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् तत्त्वज्ञानार्थदर्शनम् एतज्ञानमिति प्रोक्तम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा अज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा एतज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा एतज्ञानमिति प्रोक्तम् न्यथा अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ञथा एतज्ञथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ञानमिति प्रोक्तमज्ञानं यदतोन्यथा एतज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ञथा एत ज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ञथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ञ अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थम् एतद् अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तमज्ञानम् यदतोऽन्यथा सर्वम् श्रीकृष्णार्पणमस्तु